orders. अष्टमोध्यायः श्री विश्वामित्र का माया सूकर के द्वारा श्री राजा हरिश्चंद्र के उद्यान को नष्ट कराना। श्री व्यास उवाच, कदाचित् तु हरिश्चंद्रो मृगया संवनम् ययो अपश्यादुदतीं बालां सुन्दरीं चारुलोचनां तामप्रीतं महाराज पामनीं करुणापरः पद्मपत्र विशालाक्षे किं हृदि शिवरानने केनाचि पीडितात्यरतम् किं ते दुःखं वदासु मे अथ त्वं विजने घोरे कस्ते भर्ता पिता थवा न बाधते च राज्ये मे राक्षसोऽपि पराङ्गना संहन्मे तरसा कान्ते यस्त्वां सुन्दरि बाधते ब्रूहि दुःखं वरारोहे स्वस्था भवति सोदरे विषये मम पापात्मा न तिष्ठति सुमध्य मे इति तस्य वचा श्रुत्वा नारे तं ब्रवीन् नृपम् प्रमृज्य शोणिवदनात् हरिश्चन्द्रम् निपोत्तमम् श्री नारी उवाच राजन्मां बाधतेत्यर्थम् विश्वामित्रो महामुने तपा करोति यद्घोरम् मदर्थम् कोशिको वने तेनाहम् दुःखिता राजन् विषये तव सुव्रता विद्धि मां कमनां कान्ताम् पीडिता मुनिना भृशम् श्रीराजा उवाच स्वस्था भव विशालाचे न ते दुःखम् भविष्यते तमहम् वारयिष्यामि मुनिम् तापपरायणम् इत्याश्वास्य त्रियम् राजा तरसा मुनिसन्निधो नत्वा प्रणम्य शिरसा तमुवाच महीपते स्वामिन् किम् क्रियते इत्यर्थम् तपसा देह पीडनम् किमर्थम् ते समारम्भो ब्रूहि सत्यम् महामते वाञ्छितम् तव गाधेय करोमि सफलम् किल तिष्ठो तिष्ठ तरसा तपसा नमता परम् विषये मम सर्वज्ञ न कर्तव्यम् सुदारुणम् लोकपीडातरम् घोरम् तपा केनापि कर्चित् इत्थम् निषिध्यतम् राजा विश्वामित्रम् विहम् ययो मनसा क्रोधमाधाय गतोऽसौ कौशिको मुनि स गत्वा चिन्तयामास निपतित्याम साम्प्रतम् वसिष्ठस्य च संवादम् तपसा प्रतिषेधनम् कोपाविष्टेन मनसा प्रतिकारमताकरोत् विचिन्त्य बहुधा चित्ते दानवम् घोर विग्रहम् प्रेषयामास तद्देशम् विधाय सुकराकृतिम् सोतिकायो महाकाला कुर्वन्नादम् सुदारुणम् राज्ञा चोपवने प्राप्ता प्रासयन् रक्षका तदा बालकीनाम् च खण्डानि कदम्बानाम् तथैव च यूतिकानाम् च बिन्दानि कम्पयश्च मुहुर्मुहु दन्तेन विलिखन् भूमिम् समुन्मूलयते द्रुमान् चम्पकान् केतकी खण्डान् मल्लिकानाम् च पादपान् करबीरानुशीरांश्च निचकान् शुभान् मृदून् मुचुकुन्दान् अशोकांश्च बकुलांस्तिलकाश्च तथा उन्मूल्य कदरम् तच्च चकारासु करो वने वाटिका रक्षका सर्वे रुद्रवो शस्त्रपाणयः हा हेते चुक्रशो तत्र मानकाराभिसातुरा बाणे सन्ताड्यमानोऽपि यदा त्रस्तो नवे मृगः रक्षकान् पीडयामास कोलकालसमद्युते ते तदाति भयाक्रान्ता राजानम् शरणम् ययो तमुशुस्त्रायित्राहीति वेपमाना भयाकुला तानागतान् समालोक्य भयातान् गोपते तदा प्रपच्च किम् भयम् कस्मान् मा ब्रुवन्तु समागता नाहम् विवेमि देवेभ्यो राक्षसेभ्यश्च रक्षका क
तस्माद्वयं समुत्पन्नं तद्भवन्तु ममाग्रतः अन्विचेकेन बाणेन तं शत्रुं दुर्भगं किल यो मेराति समुत्पन्नो लोके पापमते खलः देवो वा दानवो वापि तं निहन्मि तरेषि ते क्वतिष्ठति कियद्रूपं कियद्बल समन्वितः श्रीमाराकार उवाच न देवो न च दैत्योऽस्ति न यक्षो न च किन्नरः कश्चित् कोलो महाकायो राजतिष्ठन्ति कानने पुष्पवृक्षानते मृदून् दन्ते तोन्मूलयत्यसो विदीर्णं तद्वनं सर्वं सुकरेणातिरं हस विशिखे ताडितोऽस्माभिः दृशद्वे कुटिले तदा न विभेति महाराज हन्तुमस्मानुपाद्रवत् श्रीव्यास उवाच इत्याकर्ण्यवचातेषां राजा कूपसमाकुलः अश्वमारुह्यतसा जगामोपवनं प्रति सैन्येन महता युक्तो गजाशरथ संयुतः पदातिवृन्दसहिता प्रयोवनमुत्तमम् तत्रापश्यन् महाकोलम् गुरुगुरन्तम् भयानकम् वनम् भग्नम् च संवीक्ष राजा क्रोधयुतोऽभवत् चापे बाणम् समारोप्य विकृत्य च शरासनम् तमहन्तुम् सोकरम् पापम् तरसा समुपाक्रमत् समालोक्य च राजानम् चापहस्तम् रुषाकुलम् सम्मुखोऽभ्यद्रवत्तूर्णम् कुर्वन् शब्दम् सुदारुणम् तमायान्तम् समालोक्य वराहम् विकृताननम् मुमोच विशिखम् तस्मिन् हन्तुकामो महीपते वञ्चयित्वाथ तद्बाणम् सुकरतरसा बलात् निर्जगाम महावेगात् समुलिङ्ग्य नृपं तदा गच्छन्तं तं समालोक्य राजा कूपसमन्वितः मुमोच विशिखा शिक्षा चापमाकृष्य यत्नतः क्षणं दृष्टिपथं वाक्य क्षणं च दर्शनं गतः कुर्वन् बहुविधा रावं सुकरं समुपाद्रवत् हरिश्चन्द्रोऽति कुपितो मृगस्यानुजगामः अश्वेन वायुवेगेन विकृष्य च शरासनम् हिता तथा तथा सैन्यम् अगमच्छ वनान्तरम् एकाकीनिपतिकोलम् व्रजन्तम् समुपाद्रवत् मध्याह्ने समये राजा सम्प्राप्तो विजने वने त्रिषिता चुदितोऽत्यर्थम् बभूव शान्तवाहन सुकरो दर्शनम् प्राप्तो राजा चिन्तातुरोऽभवत् मार्गभ्रष्टोऽति विपिने दारुणे दीनवत्सितः किं करोमि क्व गच्छामि न सायोऽस्ति मे वने आगता स्वपता कुत्र व्रजामीति व्यचिन्तयत् एवं चिन्तयता तत्र विपिने जनवर्जिते राजा चिन्तातुरोपश्यन् नदीं शुभमलोदकाम् वीक्ष माम् मुदितो राजा पापयित्वा तुरङ्गकम् अस्तादुत्तीर विमलम् पपूपानीयमुत्तमम् जरम् पीत्वा निपातत्र सुखमापमहीपते कियेत नगरम् गन्तुम् दिग्भ्रमेणातिमोहितः विश्वामित्रस्तु सम्प्राप्तो वृद्धब्राह्मणरूपधृक् न नाम वीक्ष राजातम् प्रीतिपूर्वम् द्विजोत्तमम् समुवाच गाधिराज समणन्तम् नृपोत्तमम् स्वस्ति तेऽस्तु महाराज किमर्थम् इह चागतः एकाकी विजने राजन् किं च कीर्षितमात्रते ब्रूहि सर्वम् स्थिरो भूत्वा कारणम् नृपसत्तम श्रीराजा उवाच सुकरोति महाकायो बलवान् पुष्पकाननम् समुपेत्य ममर्दासो कोमलान् पुष्पपादपान् तम् निवारयितुम् दुष्टम् करे कृत्वा च कार्मुकम् स सैन्योऽहम् स नगरान् निर्गतो मुनिसत्तमः गतोऽसौ दिक्पथात्वापो मायावी क्वापि वेगवान् पृष्ठतोमपि प्राप्ता सैन्यम् क्वापि गतम् मम
चुदिताश्चाहम तेन भ्रष्टा विहागता न जाने पुरमार्गम च तथा सेन गतिम मुने पंथानम दर्शया विभु प्रजामि नगरम प्रते ममात्र बाह्य योगेन प्राप्तस्त्वं विजने वने अयोध्याधिपतिश्चाहम हरिश्चन्द्रोति विश्रुतः राजसो यस्य कर्ता च वाञ्छितार्धपदा सदा धनेता यदि ते ब्रह्मन् यज्ञार्थं द्विजसत्तमा आगन्तव्यामयोध्यायाम् दास्यामि विपुलं धनम् ॐ श्रीमद्देवी भागवते महापुराणे अष्टादश सहस्र्यां संहितायां सप्तम स्कंधे राजा श्री हरिश्चंद्र द्वारा श्री वृद्ध ब्राह्मण धनदान प्रतिज्ञा वर्णनम नाम अष्टादशोध्यायः संपूर्णम्।